ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ಮೈ ಫುಡ್ ಆ್ಯಂಡ್ ಸ್ಪಿರಿಚುಲಿಟಿ ಚಾನಲ್ಗೆ ಸ್ವಾಗತ ಸ್ನೇಹಿತರೆ ಸರ್ವ ಮಂಗಳ ಮಾಂಗಲ್ಯ ಶಿವಿ ಸರ್ವಾರ್ಥ ಸಾಧಿಕೆ ಶರಣಿ ದ್ರಂಬಿಕೆ ದೇವಿ ಎಲ್ಲಮ್ಮ ನಮೋಸ್ತತೆ ಎಲ್ಲರಿಗೂ ಭಾರತ ಹುಣ್ಣಿಮೆಯ ಶುಭಾಶಯಗಳು ಸ್ನೇಹಿತರೆ ಇವತ್ತು ನಾನು ನಮ್ಮ ಮನೆಯ ಕುಲದೇವತ ಶ್ರೀ ರೇಣುಕಾ ಯಲ್ಲಮ್ಮ ದೇವಿ ಹಾಗಾಗಿ ಯಲ್ಲಮ್ಮ ದೇವಿಯ ಸ್ತೋತ್ರವನ್ನು ಹೇಳೋಕುಂತೀನಿ ಭಗವಾನ್ ಪರಶುರಾಮನ ಅವರು ವಿರಚಿತ ಇದು ಯಾರ ದೇವಿ ಕುಲದೇವಿಯ ತಾರ ಎಲ್ಲರೂ ತಪ್ಪದೆ ಹೇಳಕ್ಕೆ ಸಾಧ್ಯ ಆದರೆ ಹೇಳ್ರಿ ಇಲ್ಲಾಂದ್ರೆ ಕೇಳಿರಿ ಎಲ್ಲರೂ ಕೇಳಿದರೂ ಸಾಕು ಮನೆಯೊಳಗೆ ಸಂತೋಷ ನೆಮ್ಮದಿ ಆರೋಗ್ಯ ಆಯುಷ್ಯಕ್ಕಾಗಿ ಕುಲದೇವಿಯನ್ನು ಎಲ್ಲರೂ ಆರಾಧನೆ ಮಾಡಲೇಬೇಕು ಸ್ನೇಹಿತರೆ ನೆಯ ಪೂಜೆ ನೈವೇದ್ಯ ಮುಗಿದ ತಕ್ಷಣ ಒಂದು ಹತ್ತು ನಿಮಿಷ ಕುಂತ್ಕೊಂಡು ಒಂದು ನಿಮ್ಗೆ ಸಾಧ್ಯ ಆದರೆ ಹೇಳ್ರಿ ಇಲ್ಲಾಂದ್ರೆ ಕೇಳಿ ಆ ತಾಯಿಯ ಕೃಪೆಗೆ ಪಾತ್ರ ಆಗ್ರಿ ಬರೀ स्तोत्र यावत् नोडो न श्री रेणुकास्तोत्र श्रीपरशुराम उवाच ॐ नमः परमानन्दे सर्वदेवमयी शुभे अकारधिक्षकारान्तं मातृकामन्त्रमालिनी एकवीरे एकरूपे महारूपे अरूपिणी अव्यक्ते व्यक्तिमापन्ने गुणातीते गुणात्मिके कमले कमलाभासे रुत्सप्रतरणी कालये नाभीचक्रस्थिति देवी कुण्डली तन्तुरूपिणी वीरमाता वीरवन्द्या समरप्रिये वेदमाता वेदगर्भे विश्वगर्भे नमोऽस्तुते राममातर्नमस्तुभ्यं नमस्ते लोक्यरूपिणी मह्यादि पंचभूता जमदग्निप्रियशुभे येस्तु भक्त्या स्तुता मोक्ष प्रदे देवी कामेश्वरी नमोस्तुते नमोस्तुते निराल परमानंद्रहे पंचभूतात्मक भावा विवर्जिते महारौद्रे महाकाये सृष्टि संहारकारिणी ब्रह्माोलकाे विश्वरूपे नमोस्तुते चतुर्भुजे खड्गहस्ते महाडमुरधारिणी धरे देवी एकवीरे नमोस्तुते नीलांभरे नीलवर्णे मयूर पिचधारिणी धनुर्वामी दक्षिणी भाणधारिणी सहस्रार्जुनभञ्जनी एकं शरःपुरा स्थित्वा रक्तपात्रे च पूरितं बृथधारापिबं देवि रुधिरं दैत्यदेहजं रक्तवर्णे रक्तदन्ते खड्गलाङ्गलधारिणी वामहस्ते च खड्वाङ्गं ढमरुं चैव दक्षिणे प्रेतवाहनके देवि ऋषिपत्नी च देवते एकवीरे महारौद्रे विश्वभैरवी योगिनी योगयुक्ता च महादेवी महेश्वरी कामाक्षी भद्रकाली च हुंकारी त्रिपुरेश्वरी रक्तवक्त्रे रक्तनेत्रे महात्रिपुरसुन्दरी रेणुकासूनुयोगी च भक्तनामभयङ्करी भोगलक्ष्मीर्योगलक्ष्मी दिव्यलक्ष्मी च सर्वदा कालरात्रिमहारात्रि शिवप्रिये भक्तानां श्रीपथे देवी लोकत्रयविमोहिनी क्लीं कारि कामपीठे च श्रीं खारी च प्रबोध्यता श्रीं खारी च श्रिया देवी सिद्धलक्ष्मी च सुप्रभा महालक्ष्मीच्च कौमारी कौभेरी सिंहवाहिनी सिंहप्रेतासनी देवी रौद्री क्रूरावतारिणी दैत्यमारी कुमारी च रौद्रदैत्यनिपातिनी त्रिनेत्राश्वेतरूपा च सूर्यकोटिसमप्रभा खड्गिनी बाणहस्ता महिषवाहिनी महाकुण्डलिनी साक्षात् कङ्काली भुवनेश्वरी कृत्तिवासा विष्णुरूपा हृदया देवतामया देवमारुतमाता च भक्तमाता च शङ्करी चतुर्भुजे चतुर्वक्त्रे स्वस्ति पद्मासनस्थिते पञ्चवक्त्रा महागङ्गा गौरी शङ्करवल्लभा कपालिनी का देवमाता कामधेनुस्त्रयोगिनी का विद्या एकमहाविद्या श्मशानप्रेतवासिनी देवत्रिगुणत्रैलोक्या जगत्त्रयविलोकिनी रौद्रा भवानी भववल्लभा काली कपालिनी क्रोधा मातङ्गी वेणुधारिणी रुद्रस्य न पराभूता रुद्रदेहार्धधारिणी जया च विजया चैव अजया च पराजिता रेणुकायै नमस्तेऽस्तु सिद्धदेव्यै नमो नमः श्रियै देव्यै नमस्तेऽस्तु दीननाथे नमो नमः जय त्वं देवदेवेशि सर्वदेवी नमोऽस्तु ते देवदेवस्य जननि पञ्चप्राणप्रपूरिते तत्प्रसादाय देवेशि देवाङ्क्रदन्ती विष्णवे महाबले महारौद्रे सर्वधैत्यनिपातिनी बुद्धिधा शक्ति कुण्डली तन्तुरूपिणी षट् चक्रमेणी देवी योगिनी दिव्यरूपिणी कामिका कामरक्ता च लोकत्रयविलोकिनी महानिद्रा मध्यनिद्रा मधुखैटभवञ्जिनी भद्रकाली स्त्रीसन्ध्या च महाकाली कपालिनी रक्षिता सर्वभूतानां दैत्यानां च क्षयङ्करी शरण्यं सर्वसत्त्वानां रक्ष त्वं परमेश्वरी त्वामाराधयते लोके तेषां राज्यं च भूतले आषाढे कार्तिके चैव पूर्णे पूर्णचतुर्दशी अश्विनी पौषमासे च कृत्वा पूजां प्रयत्नतः गन्धपुष्पैच्छ नैवेद्य स्तोषितां पञ्चभीसह यं यं प्रार्थयते नित्यं तं तं प्राप्नोति निश्चितं तत्त्वं मे वरदे देवि रक्ष मां परमेश्वरी तव वामाङ्कितं देवि रक्ष मे सकलेश्वरी सर्वभूतोदये देवि प्रसादवरदे शिवे श्रीदे उवाच वरं ब्रूहि राज्यं कुरु महीतले मामाराध्यते लोके भयं क्वापि न विद्यते मम मार्गे च आयान्ति बीर्धेवि मम सन्निधौ अभार्यो लभते भार्यां निर्धनो लभते धनम् विद्यां पुत्रमवाप्नोति अवाप्नोति शत्रुनाशं च विन्दति अपुत्रो लभते पुत्रान् बद्धो मुच्येत् बन्धनात् कामार्थी लभते कामं रोगी आरोग्यमाप्नुयात् मम आराधनं नित्यं राज्यं प्राप्नोति भूतले सर्वकार्याणि सिद्धन्ति प्रसाधान्येन संशयः सर्वकार्यण्यवाप्नोति दीर्घायुच्च लभेत् सुखी श्रीपरशुराम उवाच अत्र स्थानेषु भवताम् अभयं कुरु सर्वदा यं यं प्रार्थयते नित्यं तं तं प्राप्नोति निश्चितं प्रयागे पुष्करे चैव गङ्गासागरसङ्गमे स्नानं च लभते नित्यं नित्यं च चरणोदकम् इदं स्तोत्रं पटे नित्यं ತ್ರಿಸಂಧ್ಯಂ ಶ್ರದ್ಧೆಯನ್ವಿತ ಸರ್ವಾನ್ ಕಾಮನಾ ವಾಪ್ನೋತಿ ಪ್ರಾಪ್ಯತೆ ಪರಮಂ ಪದಂ ಇ ಶ್ರೀವಾರಾಣಿ ಪರಶುರಾಮಕೃತ ಸಂಪೂರ್ಣಂ ಸಂಪೂರ್ಣ ಶ್ರೀಕೃಷ್ಣಾರ್ಪಣಮಸ್ತು ನೋಡಿದ್ರಲ್ಲ ಸ್ನೇಹಿತರೆ ಎಷ್ಟು ಅದ್ಭುತವಾಗಿರುವಂಥ ಮಾತಾ ರೇಣುಕಾದೇವಿಯ ಸ್ತೋತ್ರವನ್ನು ನೀವು ಹೇಳಿ ಆ ದೇವಿಯ ಕೃಪೆಗೆ ಪಾತ್ರರಾಗ್ರಿ ಥ್ಯಾಂಕ್ಸ್ ಫಾರ್ ವಾಚಿಂಗ್ ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ಜೈ ಶ್ರೀ ಕೃಷ್ಣ